तृष्णां छिन्दि भज क्षमां जहि मदं पापे रतिं मा कृताः। सत्यं ब्रूह्यनुयायि साधुपदवीं सेवस्व विद्वज्जनान्। मान्यान् मानय विद्विषोऽप्यनुनय ह्याच्छादयस्वान् गुणान्। कीर्तिं पालय दुःखिते कुरु दयामेतत्सतां लक्षणम्। सर्वेभ्यः नमो नमः। एतस्य पद्यस्य पदच्छेदं पश्यामः। तृष्णां छिन्दि भज क्षमां जहि मदं पापे रतिं मा कृताः। सत्यं ब्रूहि अनुयाहि साधुपदवीं सेवस्व विद्वज्जनम्। मान्यान् मानय विद्विषः अपि अनुनय प्रच्छादय स्वान् गुणान्। कीर्तिं पालय दुःखिते कुरु दयाम् एतत् सतां लक्षणम्। अत्र कविः सतां लक्षणानि उक्त्वा तत्सर्वं तव जीवने भवतु इति अत्र पठितारं वदति। कानि लक्षणानि सन्ति सताम्? एकैकशः वयं पश्यामः। प्रथमं तावत् सः वदति तृष्णां छिन्दि। तृष्णे स्पृहा पिपासे द्वे। तृष्णा इत्यस्य पिपासा इत्यपि अर्थः वर्तते, स्पृहा इत्यपि अर्थः वर्तते। स्पृहा इत्युक्ते कामः, आशा। तां तृष्णां छिन्दि। छिद् इति धातुः लोट् लकारस्य मध्यमपुरुष ऐकवचनम्। इत्युक्ते वैराग्यशस्त्रेण तृष्णां छिन्दि इत्यर्थः। छेदनं करोतु। यदि वैराग्यं वर्तते तदा तृष्णा न भवति। अग्रे सः वदति भज क्षमाम्। क्रोधादिकारणे चित्तस्य निराकुलत्वं सा एव क्षमा इति उच्यते। क्षितिक्षान्त्योः क्षमायुक्ते इति कोशकारः वदति। क्षान्तिः अस्ति चेत् कवचेन किं, क्षान्तिश्चेत् कवचेन किम् इति एकं पद्यं लिखितवान् एव अस्ति कविः। पूर्वमेव वयं पठितवन्तः। सहनशीलता अस्ति चेत् सा एव अस्माकं कवचं भवति, रक्षणं करोति। अतः क्षमां भज, सर्वदा धारय इत्यर्थः। जहि मदम्। मदं मदः दर्पोवलेपोवष्टम्भश्चित्तोद्रेको स्मयो मदः। मदं जहि, मदं त्यजतु अथवा तस्य वधं करोतु, मारयतु। किमर्थं? यदि मदः अस्ति तर्हि मोहः भवति, तेन सम्यक् दर्शनं न भवति जगतः, स्वनाशः भवति। अतः मदं जहि, त्यज इति वदति। पापे रतिं मा कृताः। पापे, पापकर्मणि, पापं किल्बिषकल्मषं। रतिं मा कृताः, तत्र रतः मा भवतु। यदि पापे रतः भवति तर्हि धर्मग्लानिः भवति, तेन नरकं यास्यति
अतः पापं मा करोतु इति कविः वदति। सत्यं ब्रूहि, तथ्यं सत्यं ऋतं, ऋतम् एव सर्वदा ब्रूहि वद। सत्यम् इत्युक्ते कथं सत्यं वक्तव्यं वयं जानीमः। सत्यं ब्रूयात् प्रियं ब्रूयात्, न ब्रूयात् सत्यमप्रियं, प्रियञ्च नानृतं ब्रूयात्, एषः धर्मः सनातनः। तदनुगुणमेव सत्यं सत्यवचनं वक्तव्यं। सत्यादपि हितं भवेत् इति अस्ति। यद् भूतहितमत्यन्तम् एतत् सत्यं मतं मम इत्यपि वचनं वर्तते। इत्युक्ते भूतहितं यत् साधयति तद्वचनमेव सत्यवचनं। तादृशं वचनं ब्रूहि। अनुयाहि, अनुयाहि साधुपदवीम् इति वदति। याहि नाम गच्छ, अनुयाहि तस्मिन् मार्गे अनुगमनं कुरु। पदवी इत्युक्ते मार्गः इत्यर्थः। वर्त्ममार्गाध्वनः पन्थाः पदवी इति कोशकारः वदति। साधुपदवीं, साध्वी पदवी साधुपदवी, ताम् अनुयाहि, अनुसर। न्यायमार्गे एव सर्वदा चल इति सः वदति कविः। सेवस्व विद्वज्जनं, विद्वज्जनं सेवस्व, सेवां करोतु, सेवां कुरु विद्वज्जनानां। विद्वान् विपश्चित् दोषज्ञः संसुधिः कोविदो बुधः। बुधजनानां पंडितानां सेवां कुरु इति वदति। किमर्थं करणीया पंडितानां सेवा? तत्र उक्तं वर्तते स्मृतौ, यस्तु पर्यटते देशान् पंडितान् उपसेवते तस्य विस्तारिता बुद्धिः तैलबिन्दुरिवाम्भसि। यः देशान् पर्यटते, पर्यटनं करोति, पंडितानाम् उपसेवनम्, उपनाम समीपे, समीपे स्थित्वा सेवनं करोति, तेषां सेवां करोति, तस्य बुद्धिः विस्तारिता भवति। अतः पंडितानां सेवा करणीया। मान्यान् मानय, ये मान्याः सन्ति, पूज्याः सन्ति समाजे, तेभ्यः मानं दातव्यम्। मानय इति वदति। अपूज्या यत्र पूज्यन्ते पूज्या चैवावमानिताः, अयशो महदाप्नोति धनाद्धर्माच्च हीयते इति स्मृतिः वदति। इत्युक्ते पूज्याः सर्वदा पूजनीयाः। ये अपूज्याः सन्ति तेषां पूजा न करणीया। यदि तथा क्रियते, अपूज्यानां पूजा, पूज्यानाम् अवमाननं च यदि क्रियते, अयशः अकीर्तिः आयाति, पुनः धनं धर्मः च हीयते। अतः मान्यान् मानय इति वदति कविः। विद्विषोऽपि अनुनय, विद्विषः अपि अनुनय। विद्विषः इत्युक्ते शत्रवः। द्विड्विपक्षाहितामित्रदस्युशात्रव शत्रवः इति कोशकारः वदति। तन्नाम शत्रून् अपि अनुनय इति वदति। तेभ्यः द्विष इति न वदति, द्वेषं करोतु इति न वदति। अनुनय, सम्यक् रीत्या तैः सह व्यवहारं कुरु। यदि शक्यते चेत् किमर्थं
द्विषति इति वदतु, तेन तेषां परिवर्तनमपि भवितुमर्हति। प्रच्छादय स्वान् गुणान् प्रच्छादय इति वदति। स्वस्य गुणः कदापि न दर्शनीयः। गुणः भवेत्, दर्शनीयः इत्युक्ते तस्य पालनं न करणीयम् इत्यर्थः नास्ति। इदानीं विनयगुणः अस्ति, विनयः न दर्शनीयः इत्युक्ते तस्य पालनं न करणीयम् इत्यर्थः नास्ति। मयि विनयः अस्ति इति उद्घोषणा करणीया नास्ति। मयि ये गुणाः सन्ति तेषाम् उद्घोषणा करणीया नास्ति। अहं गुणवान् अस्मि इति प्रचारः न करणीयः। यदि गुणवान् असि त्वं, तव गुणाः सर्वैः द्रक्ष्यन्ते एव, स्वयं प्रकटीभवन्ति। अतः स्वान् गुणान् प्रच्छादय इति वदति। अग्रे वदति कीर्तिं पालय। कीर्तिः, यशः कीर्तिः समज्ञा च। यत् कर्म कीर्तिम् आनयति तादृशं कर्म कुरु इत्यर्थः। अत्र सर्वदा कीर्तिः भवतु, अपकीर्तिः मा भवतु जगति। सर्वैः यथा मान्यः भवति तथा व्यवहारं कुरु इति कविः वदति। दुःखिते दयां कुरु, दुःखं सञ्जातमस्य इति दुःखितः। दुःख इति प्रातिपदिकं, तस्य इतच् इति प्रत्ययः वर्तते। अत्र दुःखिते इति जात्यैकवचनं। दुःखिताः सर्वे अत्र समाविष्टाः। दुःखिते दयां कुरु, करुणां दर्शय, तत्र तेषां साहाय्यं कुरु। किमर्थम् एतत् सर्वं करणीयम् इत्युक्ते एतत् सतां लक्षणम्। अत्रापि एतत् इति सर्वमपि मिलित्वा एतदिति नपुंसकलिङ्गैकवचनं अत्र प्रयुक्तं कविना। एतत् सतां लक्षणम् अस्ति। एकैकमपि लक्षणम् एतानि सर्वेपि विषयाः सद्गुणाः तत्र सज्जने भवन्ति इति कारणतः सम्पूर्णं मिलित्वा एकं लक्षणम् इत्यपि वक्तुं शक्नुमः। अतः सज्जनानां लक्षणम् इत्युक्ते यदि अस्माभिः सज्जनैः भाव्यं तर्हि अस्माभिः अपि एते मार्गाः अनुसरणीयाः। तथैव व्यवहारः अस्माभिः अपि करणीयः। अतः एवं सर्वं कुरु इति कविः उपदिशति अत्र। पुनरेकवारं वयम् एतस्य अन्वयं पश्यामः। तृष्णां छिन्दि क्षमां भज मदं जहि पापे रतिं मा कृथाः सत्यं ब्रूहि साधुपदवीम् अनुयाहि विद्वज्जनं सेवस्व मान्यान् मानय विद्विषः अपि अनुनय स्वान् गुणान् प्रच्छादय कीर्तिं पालय दुःखिते दयां कुरु एतत् सतां लक्षणम्। अत्र समुच्चयालङ्कारः वर्तते, दीपकालङ्कारः अपि विद्यते। शार्दूलविक्रीडितं वृत्तम् एतस्य पद्यस्य। एतस्य मधुरं गानं भवन्तः श्रुतवन्तः। ध्वनिः आसीत् डॉक्टर कृ गणपतिभट्टमहोदयस्य। अनुसन्धानकारः महाबलभट्टः गोवा। धन्यवादः।